वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निकमहाभाष्ये अष्टमाह्निके नपदान्तसूत्रे वरे यलोपविधिः इत्यादयः ये अंशाः वर्तन्ते तान् पाठयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति नपदान्तद्विर्वचनवरे इत्यादि सूत्रेण स्थानिवत्वं निषिध्यते। तत्र पदान्तद्विर्वचन वरे यलोप इति वर्तते किल। वरे यलोप इत्यत्र वरे इति यलोपस्य विशेषणम् अथवा वरे पृथक् वर्तते, यलोप इति पृथक् वर्तते। वरे लुप्तं न स्थानिवत् यलोपविधिं प्रति न स्थानिवत् इति अयं प्रथमः अंशः। द्वितीयः अंशः यलोपविधिं प्रति न स्थानिवत् इत्यस्य कण्डूतिः इति उदाहरणम्। यलोपविधिं प्रति स्थानिवत्वनिषेधेन तत्र अल्लोपस्य स्थानिवत्वाभावात् यलोपः सिद्ध्यति। तृतीयः अंशः स्वरदीर्घयलोपेषु लोपाजादेशो न स्थानिवत् इति विशेषरूपेण वक्तव्यम्। स्वरे दीर्घे यलोपे च लोपरूपः यः अजादेशः वर्तते स एव स्थानिवन्न भवति इति वक्तव्यम् इति। चतुर्थः अंशः तत्तर्हि वक्तव्यं लोपरूपाजादेशः न स्थानिवत् इति अवश्यं वक्तव्यम् इत्युक्तौ न वक्तव्यम् अयमर्थः सूत्रत एव सिद्ध्यति इति प्रदर्शितम्। पंचमः अंशः क्वौ लुप्तं न स्थानिवत् तस्य उदाहरणानि प्रदर्श्यन्ते। अन्तिमः अंशः लुकि न स्थानिवत् लुकि स्थानिवत्वनिषेधस्य किं फलम् इति पाठ्यांशे विव्रियते। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः तत्र नपदान्तसूत्रे वरे यलोपविधिः इति वर्तते। वरे यलोपः वरे इति यलोपस्य विशेषणं वरे यलोपविधिं प्रति न स्थानिवत् इत्युच्यते। तर्हि यायावरः तत्र आलोपे कर्तव्ये अल्लोपस्य स्थानिवत्वनिषेधः न भवेत्। स्थानिवत्वप्रसक्तौ आलोपापत्तिः। अयम् एकः दोषः। नाम वरे यलोपविधिं प्रत्येव न स्थानिवत् इत्युक्तं। यायावरः इत्यत्र आलोपः क्रियते, आलोपः नेष्यते, तदानीम् अल्लोपस्य स्थानिवत्वे आलोपः प्रसज्येत। आतोलोप इति च इति। तद्वारणाय वरे अयलोपविधिं प्रति न स्थानिवत् इति न्यासः कर्तव्यः। वरे अयलोपविधिं प्रति अलोपविधिं प्रति न स्थानिवत् एवं यलोपविधिं प्रत्यपि न स्थानिवत्। तत्र अलोपविधिं प्रति न स्थानिवत् इत्युक्तत्वेन यायावरः इत्यत्र स्थानिवत्वं नास्ति। अन्यः अंशः वरे लुप्तं न स्थानिवत् यायावरः
एवं यलोपविधिं प्रति च न स्थानिवत्। इदानीं विशेषणविशेष्यभावः नास्ति। वरे लुप्तं न स्थानिवत् पृथक्, यलोपविधिं प्रति न स्थानिवत् पृथक्, यलोपविधिं प्रति न स्थानिवत् इत्यस्य कण्डूतिः इति उदाहरणं प्रदर्शितं। तत् निरस्तं। ततः सौरी इति उदाहरणं प्रदर्शितं। सौर्य आ ई, तत्र सौर्य इत्यत्र अकारस्य लोपः, ईकारपरत्वेन अकारस्यापि लोपः, सूर्यतिष्यागस्य इति यकारस्य लोपः। एतदपि प्रयोजनं प्रत्याख्यातं। तर्हि यलोपविधिं प्रति किम् उदाहरणं? ब्राह्मणकण्डूतिः, क्षत्रियकण्डूतिः, तिच् प्रत्ययः। तिच् तौ च संज्ञायां यलोपविधिं प्रति स्थानिवत्व निषेधः। यलोपविधिं प्रति स्थानिवत्व निषेधे ब्राह्मण कण्डूतिः तत्र स्थानिवत्वं नास्ति, अतः यलोपः सिद्ध्यति। अन्यः अंशः स्वरे दीर्घे यलोपे च कर्तव्ये लोपरूप अजादेश एव न स्थानिवत्। सर्वोपि अजादेशः स्थानिवत् न। कः? स्वरे कर्तव्ये, दीर्घे कर्तव्ये, यलोपे कर्तव्ये लोपरूप अजादेशस्यैव स्थानिवत्व निषेधः। स्वरस्य आकर्षिकः ष्ठल् प्रत्ययः, चिकीर्षकः, एवं रीत्या उदाहरणानि दर्शितानि। तदनन्तरमुक्तं तत्तर्हि वक्तव्यं लोपरूप अजादेशः न स्थानिवत् इति वक्तव्यं किल इत्युक्तौ कथन आवश्यकता नास्ति, सूत्रत एव सः अर्थः लभ्यते इति प्रतिपादितम्। अन्यः अंशः क्वि लुगुपधात्व चङ्पर निर्ह्रास कुत्वेषु उपसङ्ख्यानम्। उपसङ्ख्यानं स्थानिवत्व निषेधः वक्तव्यः। क्वौ लुप्तं न स्थानिवत्, लुकि न स्थानिवत्। अनयोः उदाहरणानि पाठ्यांशे प्रस्तुतानि। न पदान्तद्विर्वचन वरे यलोप स्वरसवर्णानुस्वार। तत्र वरे यलोपविधौ न स्थानिवत्, वरे यलोपविधौ यलोपे कर्तव्ये स्थानिवत्वं नास्ति। तस्य प्रयोजनं किमुक्तं? यायावरः यङन्तात् या धातोः द्वित्वे ततः यश्च यङः वरच् प्रत्यये यायाय अल्लोपः यलोपः यायावर। वरे यलोपविधिं प्रति न स्थानिवत् इत्युक्तम्। आलोपे कर्तव्ये स्थानिवत्व निषेधः न कृतः, तर्हि अल्लोपस्य स्थानिवत्वे आतोलोप इति च आकारलोपः प्राप्नोति इति दोषः दत्तः। स च दोषः परिह्रियते वरे अयलोपविधिं प्रति न स्थानिवत् इति। यलोपविधिं प्रति न स्थानिवत् वरे यलोप, तत्र वरे अयलोप इति विभागः कर्तव्यः। नाम अलोपविधिं प्रति स्थानिवत् न यलोपविधिं प्रत्यपि न स्थानिवत् इति। वरे लुप्तं न स्थानिवत्, तस्य उदाहरणं किमुक्तं? यायावरः पूर्वमेव उपपादितं। यलोपविधिं प्रति न स्थानिवत्, तस्य उदाहरणं कण्डूतिः। कण्डूयतेः कण्डूयमात्मनः इच्छति कियच् प्रत्ययः। सुप आत्मनः कियच्
ततः क्विप् कण्डूय तत्र अतो लोपः स्थानिवत्व निषेधात् यलोपः भवति नो चेत् अल्लोपस्य स्थानिवत्वे वल् परत्वाभावेन यलोपः न भवेत् इति इदं प्रयोजनं निरस्यते क्वौ लुप्तं न स्थानिवत् तेनैव इष्टं सिद्ध्यति अतः एतत् प्रयोजनं भवितुं नार्हति अन्यत् प्रयोजनमुच्यते सौरी सूर्यशब्दात् देवतार्धे अन्प्रत्ययः आदिवृद्धिः सौर्य अनन्तत्वात् ङीप् सौर्य आ ई पूर्व अकारस्य लोपः परस्य अकारस्यापि लोपः सौर्य ई सूर्यतिष्य इत्यादिना यकारस्य लोपः सौरी अत्र अल्लोपयोः उभयोः किल पूर्व अकारः पर अकारः तयोः यदि स्थानिवत्वं स्यात् तर्हि यकारस्य उपधात्वं न स्यात् अतः यलोपविधिं प्रति स्थानिवत्वनिषेधः यदि स्थानिवत्वनिषेधः तर्हि यकारस्य उपधात्वं कथम् असिद्धवदत्राभात् समानाश्रये तस्मिन् कर्तव्ये तत् असिद्धम् उभयोः मध्ये एकस्य असिद्धत्वं समानाश्रयत्वाभावेन अन्यस्य सिद्धत्वम् एवञ्च एकस्य सिद्धत्वात् तत्र यकारस्य उपधात्वं सिद्ध्यति लोपः स्थानिवत्वनिषेधस्य सौरी इति प्रयोजनं प्रदर्शितम् एतदपि प्रयोजनं प्रत्याख्यायते क्विलुगुपधात्व चङ्परनिह्रासकुत्वेषु उपसंख्यानम् उपधात्व निमित्तककार्यं तत्र स्थानिवत्वं निषिध्यते तेनैव सिद्ध्यति अतः एतत् प्रयोजनं भवितुं नार्हति इति अन्यत् प्रयोजनमुच्यते आदित्यः अदितेः अपत्यम् आदित्यः आदित्यशब्दात् देवतार्धे पुनः ण्यप्रत्ययः आदित्याय यस्येति च अकारलोपः हलोयमां यमिलोपः यकारस्य लोपः अत्र यलोपविधिं प्रति स्थानिवत्वनिषेधेन हलोयमां यमिलोपः इति लोपः सिद्ध्यति एतदपि प्रयोजनं निरस्यते पूर्वत्रासिद्धेन स्थानिवत् इति वर्तते तेनैव सिद्धत्वात् इदमपि प्रयोजनं भवितुं नार्हति इति अन्यत् प्रयोजनं प्रदर्श्यते कण्डूतिः वल्गूतिः यगन्तात् कण्डूयतेः क्तिन् प्रत्ययः कण्डूयाति अल्लोपः यलोपः यलोपविधिं प्रति स्थानिवत्वनिषेधः इति नैतदस्ति प्रयोजनम् इदमपि प्रयोजनं न क्तिनं बाधित्वा अप्रत्ययः भवति अतः कण्डूया इति रूपं भवति न तु कण्डूतिः तर्हि परमं प्रयोजनं यलोपविधिं प्रति न स्थानिवत् इत्यस्य उच्यते ब्राह्मणकण्डूतिः रोगविशेषस्य संज्ञा क्तिच् तौ च संज्ञायां क्तिच् प्रत्ययः यलोपविधिं प्रति स्थानिवत्वनिषेधेन अत्र यलोपः सिद्ध्यति इति कश्चन विशेषः उच्यते स्वरदीर्घयलोपविषये
స్వరే దీర్ఘే యలోపే చ కర్తవ్యే లోపరూపాజాదేశ ఏవ న స్థానివత్ ఇది. లోపరూపాజాదేశస్యైవ స్థానివత్వ నిషేధః. స్వరే కిముదాహరణం? ఆకర్షికః ఆకర్షేణ చరతి. తస్మిన్నర్థే ష్ఠల్ ప్రత్యయః. ఆకర్ష ఠకార ఠస్య ఇకాదేశః. ఆకర్ష ఇక యస్యేతి చ ఆకర్షికః. అత్ర అల్లోపస్య స్థానివత్వ నిషేధేన లితి చ ఇతి సూత్రేణ కకారాకారస్య ఉదాత్తత్వం సిద్ధ్యతి. ఇదమేకం ప్రయోజనం. అన్యత్ ప్రయోజనం చికీర్షకః. చికీర్ష ఇతి సన్నంతాత్ నువల్ ప్రత్యయః. అత్రాపి స్థానివత్వ నిషేధేన లితి చ ఇతి సూత్రేణ పూర్వస్య ఉదాత్తత్వం సిద్ధ్యతి. యది ఏతాదృశः నియమः న స్యాత్ నామ లోపరూపాజాదేశ ఏవ న స్థానివత్ ఇది నియమः న స్యాత్ తర్హి పంచారత్న్యః పంచారత్ని తతః జిస్ ప్రత్యయే యణాదేశే పంచారత్న్యః. అత్ర యణాదేశస్య స్థానివత్వ నిషేధः స్యాత్ తర్హి ఇగంతత్వం నాస్తి. యది ఇగంతత్వం నాస్తి ఇగంత కాల కపాల ఇత్యాది సూత్రేణ పూర్వపద ప్రకృతిస్వరः న సిద్ధ్యేత్. అతః లోపరూపాజాదేశస్యైవ స్థానివత్వ నిషేధः. ఏవంచ ప్రకృతే దోషः నాస్తి ఇతి. ఏవం దీర్ఘే లోపరూపాజాదేశ ఏవ న స్థానివత్. కిముదాహరణం? ప్రతిదీవ్నా ప్రతిదివ్ తస్మాత్ ఔనాదికః కనిన్ ప్రత్యయః. ప్రతిదివన్ తా అల్లోపో నః ప్రతిదివ్ న్. అత్ర దీర్ఘే కర్తవ్యే అల్లోపో నః స్థానివత్వ నిషేధాత్ హలి చ రేఫవాంతస్య ఉపధాయాః ఇకః దీర్ఘః ప్రతిదీవ్నా ఇది రూపం సిద్ధ్యతి. ఏవం యలోపే కర్తవ్యే లోపరూపాజాదేశ ఏవ న స్థానివత్. బ్రాహ్మణకండూతిః కండూయతేః క్తిన్ ప్రత్యయః. అతో లోపః స్థానివత్వ నిషేధేన కండూయ ఇత్యత్ర యకారస్య లోపః సిద్ధ్యతి. వాయువోః అత్ర యనాదేశస్య స్థానివత్వం నాస్తి. అతః స్థానివత్వ నిషేధాభావేన స్థానివత్వాత్ వల్పరత్వాభావేన లోపోవ్యోర్వలి ఇది లోపస్య ప్రసక్తిః నాస్తి ఇతి. ఇదానీముచ్యతే తత్తర్హి వక్తవ్యం లోపరూపాజాదేశ ఏవ న స్థానివత్ ఇది వక్తవ్యం కిల ఇత్యుక్తౌ న వక్తవ్యం. కుతః న వక్తవ్యం? లోపః నిర్దిష్టः ఆదేశः इति अनुवर्तते विधिः इति च अनुवर्तते दीर्घादयः निर्दिष्टाः यथेष्टम् अभिसम्बन्धः भवति लोपरूप अजादेश एव न स्थानिवत् इति अतः पृथक् कथन आवश्यकता नास्ति। तदानीं शंका क्रियते आनुपूर्व्येन सन्निविष्टानामेव यथेष्टम् अभिसम्बन्धः भवति अत्र आनुपूर्व्येन नैव सन्निविष्टाः इत्युक्तौ समाधीयते अनानुपूर्व्येनापि सन्निविष्टानां यथेष्टम् अभिसम्बन्धः भवति। कथं? भगिनी उदहारि या त्वं हरसि शिरसा कुंभं साचीनम् अभिद्रावन्तम् अद्राक्षीः अनड्वाहमुदहारि
అనడ్వాహముదహారి యా త్వం హరసి శిరసా కుంభం భగిని సాచీనమభిద్రావంతమద్రాక్షీ ఇది. ఉదహారి భగిని సంబోధనం. కుంభం శిరసా హరసి సాచీనం అభిద్రావంతం అనడ్వాహం అద్రాక్షీ ఇది. అనానుపూర్వ్యేనాపి యథేష్టం అత్ర సంబంధः భవతి. అతః పృథక్ కథన ఆవశ్యకత నాస్తి. క్వి లుగుపధాత్వ చంగ్ పరనిహ్రాస కుత్వేషూపసంఖ్యానం ఇది వార్తికం. క్వౌ లుప్తం న స్థానివత్ ఇది. తస్య ఉదాహరణం కండూః. కండూయమాత్మనః ఇచ్ఛతి. కండూయ శబ్దాత్ క్యచ్ తతః క్వి ప్రత్యయః. కండూయ య అల్లోపః యలోపః తతః పునః అల్లోపః యలోపః కండూః. అత్ర స్థానివత్వ నిషేధాత్ కుతః క్వౌ లుప్తం న స్థానివత్ ఇత్యుక్తం కిల. స్థానివత్వ నిషేధాత్ వల్పరత్వేన యలోపః సిద్ధ్యతి. ఏతత్ క్వౌ లుప్తం న స్థానివత్ ఇత్యస్య ఉదాహరణం కండూః ఇతి. ఇదం ఉదాహరణం ప్రత్యాఖ్యాయతే న పదాంతద్విర్వచన వరే వరే యలోప యలోప విధిం ప్రతి న స్థానివత్ తేనైవ నిర్వాహः భవతి. ఏతత్ ఏతస్య ఉదాహరణం భవితుం నార్హతి ఇతి. తదనీం ఉదాహరణాంతరం ప్రదర్శ్యతే. పిపఠీః పఠితుమిచ్చతి పిపఠిషతి. పిపఠిషతేః క్వి ప్రత్యయః. పిపఠిష అల్లోపః పిపఠిష్ సోర్లోపే ర్వోరుపధాయాదీర్ఘ ఇకః పిపఠీః ఇది రూపం. అత్ర అతోలోపస్య యది స్థానివత్వం స్యాత్ తర్హి పిపఠిష్ పిపఠిర్ రేఫాంతస్య పదత్వం నాస్తి, దీర్ఘः న భవేత్. కేన సూత్రేణ దీర్ఘः? ర్వోరుపధాయాదీర్ఘ ఇకః ఇతి. ఇదమపి ప్రయోజనం ప్రత్యాఖ్యాయతే. దీర్ఘవిధిం ప్రతి న స్థానివత్ తేనైవ నిర్వాహः భవతి ఇతి. తర్హి ప్రయోజనాంతరముచ్యతే. లౌః పౌః లూయి ధాతోః నిచ్ అచోయినితి వృద్ధిః ఆవాదేశः లావి తతః క్విప్ నేరనిటి నిలోపః. తత్ర చ్వోషూడనునాసికే చ ఇత్యనేన వూట్. వకారస్య ఊకారః లావ్ లావు ఏచేధచ్యూత్సు వృద్ధిః. లౌ లౌః ఇతి రూపం భవతి. అత్ర నిలోపస్య యది స్థానివత్వం స్యాత్ తర్హి ఊఠ్ న స్యాత్. అతః స్థానివత్వ నిషేధస్య ఇదం ప్రయోజనం ఇతి. క్వౌ లుప్తం న స్థానివత్ ఇత్యస్య ఏతదపి ప్రయోజనం నిరస్యతే. యల్లోపా వ్యంగ్యన్ గుణవృద్ధి దీర్ఘేభ్యః పూర్వ విప్రతిషేధేన ఇది ఏకం వార్తికం. పూర్వ విప్రతిషేధేన వృద్ధిం బాధిత్వా ప్రథమతః నేహ లోపః భవతి. తతః ప్రత్యయలక్షణేన వృద్ధిః. ఏవంచ ప్రకృతే
दोषः नास्ति। प्रयोजनान्तरमुच्यते लौः तत्प्रयोजनं प्रत्याख्यातं पूर्वत्र, इदमपि लौः पूर्वत्रापि लौः, परन्तु प्रक्रियायां भेदः वर्तते। अत्र लवमाचष्टे पूर्वत्र तथा नास्ति, निजन्तात् लावि इत्यस्मात् क्विप्। अत्र लवमाचष्टे तत्करोति तदाचष्टे निच् प्रत्ययः, इष्टवद्भावेन टिलोपः लवि ततः क्विप्, ऊठि लौः इति रूपम्। अत्र निलोपस्य यदि स्थानिवत्वं स्यात् ऊठ् न स्यात् इति। इदमपि प्रयोजनं प्रत्याख्यायते नैष दोषः इति। नैवं विज्ञायते क्वौ लुप्तं न स्थानिवत् इति। क्वौ विधिं प्रति न स्थानिवत्, क्वौ विधिं प्रति न स्थानिवत्, अर्थात् इदानीम् अंशद्वयम् आगतम्। क्वौ लुप्तं न स्थानिवत् इति एकः अंशः, क्वौ विधिं प्रति न स्थानिवत् इति अपरः अंशः। एवञ्च कौ विधिं प्रति न स्थानिवत्, तत्र निलोपस्य स्थानिवत्व प्रसक्तिः नास्ति, अतः इदमपि प्रयोजनं भवितुं नार्हति इत्युक्तम्। किमुक्तं? क्वौ लुप्तं न स्थानिवत् लौः, तत्र द्वयं कृतं, निलोपः अल्लोपः। निलोपः क्विपम् आश्रित्य प्रवृत्तः, क्वौ लुप्तं न स्थानिवत्, एवञ्च तस्य स्थानिवत्वं नास्ति, परन्तु अल्लोपः तादृशः न, निचं पुरस्कृत्य प्रवृत्तः, एवञ्च अल्लोपस्य स्थानिवत्वमेव वर्तते किल इति पुनः आक्षेपः भवति। क्वौ लुप्तं न स्थानिवत् लौः इति उदाहरणं प्रदर्शितं सत्यं, परन्तु तत्र निलोपस्य स्थानिवत्वे अयं निषेधः प्रवर्तते, अल्लोपस्य स्थानिवत्वे अयं निषेधः न प्रवर्तते। कुतः? अल्लोपः क्वौ लुप्तः न, अतः अत्र दोषः तदवस्थ एव किल, क्वौ लुप्तं न स्थानिवत् इत्यस्य कथम् एतत् प्रयोजनम् इत्युक्तौ तत्र उच्यते क्वौ लुप्तं न स्थानिवत् इत्येक एव अंशः न, क्वौ विधिं प्रत्यपि न स्थानिवत्। क्वौ लुप्तं न स्थानिवत्, निलोपः क्विपम् आश्रित्य, क्वौ लुप्तं न स्थानिवत्, निलोपस्य स्थानिवत्वं नास्ति, क्वौ विधिं प्रति न स्थानिवत्, तदानीम् अल्लोपस्यापि स्थानिवत्वं नास्ति। क्वौ विधिः? तत्र वकारस्य ऊठ्, एवञ्च क्वौ लुप्तं न स्थानिवत्, क्वौ विधिं प्रति च न स्थानिवत्। लवमाचष्टे लौः, एतत् क्वौ लुप्तं क्वौ विधिं प्रति च न स्थानिवत् इत्यस्य उदाहरणम् इति। लुकि न स्थानिवत्, तस्य उदाहरणानि उच्यन्ते। तस्य बिंबं बदरं, बिंबशब्दात् गौरादित्वात् ङेषु प्रत्ययः,
तदन्तात् विकारे अर्धे अनुदात्तादेश्च ऐ प्रत्ययः फले लुक् तद्धित प्रत्ययस्य लुक् लुक् तद्धित लुकि ङीषः लुक् बिम्बम् अत्र ङीषः लुक् कृतः यदि लुकः स्थानिवत्वं तर्हि बिम्ब यस्येति च लोपः प्राप्नोति अतः लुकिनस्थानिवत् इत्युक्तम् एतत् प्रयोजनं प्रत्याख्यायते नैतत् प्रयोजनं बिम्ब ङीष् बिम्बी ततः ऐ प्रत्ययः भस्याडे तद्धिते भस्याढे तद्धिते पुंवद्भावः अनन्तरं फले लुक् तद्धित लुक् बिम्बं रूपं सिद्ध्यति एवं सति लुकिनस्थानिवत् इत्यस्य प्रयोजनान्तरं प्रदर्श्यते आमलकम् आमलकी ततः नित्यं वृद्धशरादिभ्यः मयट् प्रत्ययः फले लुक् तद्धित प्रत्ययस्य लुक् लुक् तद्धित लुकि ङीष् प्रत्ययस्य लुक् ङीषः लुक् कृतः किल तस्य स्थानिवत्वात् आमलक यस्येति च इति लोपः प्राप्नोति अतः लुकि स्थानिवत्व निषेधः इत्युक्तौ एतदपि निरस्यते फले लुग्वचनानर्थक्यं प्रकृत्यन्तरत्वात् एतत् प्रकृत्यन्तरं भवति आमलकी प्रकृत्यन्तरं भवति ङीष् ङीषः लुक् तस्य स्थानिवत्वम् अस्ति वा न वा एवं नास्ति अन्यत् प्रयोजनमुच्यते पंचपटुः पंचभिः पट्वीभिः क्रीतः तद्धितार्थे विषये समासः आर्हादगो पुच्छ संख्या परिमाणात् ठक् ठक् प्रत्ययः पंचपटु ततः अध्यर्थपूर्वात् द्विगोः लुगसंज्ञायां पंचभिः पट्वीभिः इति किल तद्धित प्रत्ययस्य लुग् अनन्तरं लुक् तद्धित लुकि ङीषः लुक् प्रथमतः ठक् प्रत्ययः कृतः अध्यर्थपूर्वात् द्विगोर्लुगसंज्ञायाम् इति सूत्रेण तद्धित प्रत्ययस्य लुक् लुक् तद्धित लुकि ङीषः लुक् यदि तस्य लुकः स्थानिवत्वं स्यात् तर्हि पंचपटु ई एवं वर्तते यनादेशः प्रसज्येत अतः अत्र लुकिनस्थानिवत् स्थानिवत्व निषेधः उक्तः पंचपटुः इत्यत्र पंचपटुः इत्यत्र प्रयोजन विचारः क्रियते नैतत् प्रयोजनं कुतः भस्याढे तद्धिते इति वर्तते अतः तत्र पुंवद्भावः प्रवर्तते इत्युक्तौ ङीषः लुक् नास्ति इति तस्य अभिप्रायः तदानीम् उच्यते यत्र अजादिप्रत्ययपरत्वं यचिभं तत्रैव भसंज्ञा प्रकृते अजादिप्रत्ययपरत्वं नास्ति इत्युक्तौ आर्हात् इति ठक् प्रत्ययः कृतः
तस्य लुक् प्रत्ययलक्षणेन अजादिप्रत्ययपरत्वं वर्तते किल, भसंज्ञा वर्तते। अतः भस्य अढे तद्धिते पुंवद्भावः प्रवर्तते इत्युक्तौ वर्णाश्रये नास्ति प्रत्ययलक्षणम्, अत्र प्रत्ययलक्षणस्य प्रसङ्गः नास्ति। तर्हि भस्याडे तद्धिते इति पुंवद्भावः मास्तु। ठक्छसोश्च अनेन सूत्रेण पुंवद्भावः प्रवर्तते इत्युक्तौ ठक्छसौ न स्तः, ठक् प्रत्ययः नास्ति, कथं पुंवद्भावः इत्युक्तौ ठक् प्रत्ययः अस्ति, लुप्तः प्रत्ययलोपे प्रत्ययलक्षणम् इत्युक्तौ तत्र प्रत्ययलक्षणं स्वीकर्तुं न शक्यते। कुतः? न लुमता तस्मिन्, लुमता लुप्ते तत्र प्रत्ययलक्षणं नास्ति, अतः पुंवद्भावेन निर्वाहः न भवति। अतः पंचपटुः पुंवद्भावेन अनिर्वाहात् तत्र स्त्रीप्रत्ययस्य ङीषः स्थानिवत्वनिषेधः अपेक्ष्यते। तदर्थं लुकि न स्थानिवत् इति अवश्यं ग्राह्यम्। ङीषः लुक् कृतः, लुकः यदि स्थानिवत्वं स्यात् तर्हि दोषः आपतेत्। अतः ङीष् लुकः, ङीषः यः लुक् कृतः तस्य स्थानिवत्वनिषेधः आवश्यकः। अतः पंचपटुः इति उदाहरणम् इति। न केवलम् इदमेव समाधानम्, अन्येपि एतादृशाः वर्तन्ते यत्र पुंवद्भाव एव न दृश्यते। तदेव उच्यते येषु पुंवद्भावः नास्ति तादृशाः सन्ति प्रयोगाः। पंच इन्द्राण्यः देवताः अस्या, सास्य देवता अन्प्रत्ययः। द्विगोर्लुगनपच्ये तस्य लुक्, लुक् तद्धितलुकि ङीषः लुक्। स्थानिवत्वनिषेधेन आनुकः श्रवणं नास्ति। यदि स्थानिवत्वं स्यात् आनुकः श्रवणं प्रसज्येत। अत्र पुंवद्भावस्य प्रसक्तिरेव नास्ति। एवं पंचाग्निः, पंच अग्नाय्यः देवताः यस्य, अग्नायी कथं वृषाकप्यग्निकुसितकुसिदानामुदात्तः ऐ आदेशः ङीप् प्रत्ययः। अग्नायी पंच अग्नाय्यः देवताः अस्य, ङेपः अत्र लुक् पंचाग्निः। अत्र स्थानिवत्व निषेधेन ऐकारस्य श्रवणं नास्ति। नो चेत् यदि लुकः स्थानिवत्वं स्यात् ऐकारस्य श्रवणं प्रसज्येत। एवञ्च लुकः लुकिनस्थानिवत् इत्यस्य एतानि प्रयोजनानि।